पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रचाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये वैदेही सहितं सुरर्तुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरदादिभिः परिवृतं रामं भजे श्यामलम् सर्वदा विगतः सद्भिः समुद्रैव सिन्धुभिः आर्यः सर्वसमस्यैव सदैकप्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्रैव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्यं सोमवत्प्रियदर्शनः कालाग्निसदृशक्रोधे क्षमया पृथिवी समः धनदेन समस्त्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुम् ऐच्छत् प्रीत्या महीपतिः। ओम तत्सत्। महान् सन्तोषः। वयं इदानीं पुस्तकं स्वीकुर्मः। अत्र पुस्तके पुटसङ्ख्या 40 उत्तर 100 140 अर्थान्तरन्यास आङ्ग्लपुस्तके 140। सर्वे कृपया पुस्तकं स्वीकुर्वन्तु। अर्थान्तरन्यासः अर्थान्तरन्यास अलङ्कारः। अत्र कः विषयः इत्युक्ते प्रथमम् एक सूक्तिः किमपि एक स्टेट्मेण्ट् भवति, तदनन्तरं तस्य समर्थनं भवति। एक स्टेट्मेण्ट् तदनन्तरं तस्य समर्थनं कोर्ट् मध्ये भवति किल। प्रासिक्यूटर् वदति एषः अपराधी अक्यूस्ड् इति वदति, तदनन्तरं केन कारणेन इति समर्थनं करोति। प्रथमं एषः अपराधी ईस् अक्यूस्ड्, अनन्तरं केन कारणेन अपराधी इति समर्थनं करोति। अनन्तरम् अत्र डिफेन्स् सः किं करोति, एषः मम क्लयण्ट् निरपराधी, अनन्तरं केन कारणेन निरपराधी इति वदति। तादृशमेव अत्र अर्थान्तरन्यास अलङ्कारे प्रथमम् एक स्टेट्मेण्ट् भवति, सूक्तिः भवति अथवा उक्तिः भवति, तदनन्तरं तस्य समर्थनं भवति। अतः प्रथमम् उक्तिः तदनन्तरं समर्थनम्। अर्थान्तरन्यास अलङ्कारे किं भवति इति अहं वदन् अस्मि। तदनन्तरम् अन्य एकः विषयः, यदा स्टेट्मेण्ट् भवति प्रथमं तद् जनरल् भवितुम् अर्हति अथवा एक स्पेसिफिक् इन्स्टेन्स् भवितुम् अर्हति।
सामान्यः अपि भवितुम् अर्हति, विशेषः अपि भवितुम् अर्हति प्रथम एतत् उक्तिः। यदा प्रथम उक्तिः सामान्यः भवति चेत् तस्य समर्थनं विशेषद्वारा भवति। If the statement is general, then it is established samarthanam by specific instance. General statement bhavati chet samarthanam by specific statement. Ukti asti kila tad idanim general statement nasti, tad specific statement विशेषः विशेषद्वारा सूक्ति भवति तस्य समर्थनं सामान्यद्वारा भवितव्यम्। So if the statement is specific, then it's samarthanam through general statement. If the first statement is general, then it's samarthanam through specific statement. विपरीतं भवति। आरम्भे यत् उक्तिः सामान्य भवति चेत् तस्य समर्थनं विशेषेण भवति। आरम्भे सूक्तिः विशेष भवति चेत् तस्य समर्थनं सामान्येन भवति, विपरीतं भवति। अतः किन्तु प्रथमं यत् उक्तं तद् स्टेट्मेंट भवति तद् द्विधा भवितुम् अर्हति, सामान्य भवितुम् अर्हति, विशेष भवितुम् अर्हति। यदा सामान्य भवति चेत् तस्य समर्थनं विशेषेण, तद् विशेष भवति चेत् तस्य समर्थनं सामान्येन। अस्तु, अतः प्रथमं स्टेट्मेंट भवति तदनन्तरमेव समर्थनम्। अतः यदा श्लोके आरम्भे यत् उक्तम् अस्ति सूक्ति तद् स्टेट्मेंट तस्य समर्थनम् अग्रे भवति इति वयं जानीमः चेत् पर्याप्तम्। अनन्तरम् इदानीं पूर्वतन स्टेट्मेंट तद् जनरल भवितुम् अर्हति, तद् स्पेसिफिक् भवितुम् अर्हति, सामान्य भवितुम् अर्हति, विशेष भवितुम् अर्हति। यदपि भवतु तस्य समर्थनं विपरीतमेव भवितव्यम्। सामान्यस्य समर्थनं सामान्येन न भवति, विशेषस्य समर्थनं विशेषेण न भवति। एतद् अर्थान्तरन्यासः। बहुधा अस्माकम् एतद् सुभाषितानि पश्यामः चेत् बहु अधिकम् एतस्य एव प्रयोगः भवति। अत्र बहु परिचितविषयः एव। इदानीं पश्यामः चेत् स्पष्टं भवति। अत्र उदाहरणमस्ति, हनुमान् अब्धिम् अतरत् दुष्करं किं महात्मनाम्। अत्र पश्यतु, हनुमान् अब्धिम् अतरत्, अत्र सः लङ्कां गतवान् किल। अत्र समुद्रः अस्ति, समुद्रस्य लङ्कनं कृत्वा सः लङ्कां गतवान् हनुमान्। अतरत् लङ् तीर्णवान्, तस्य एतत् स्टेट्मेंट एतत् कीदृशमस्ति, हनुमान्। अतः एक स्पेसिफिक् स्टेट्मेंट, विशेष उक्तिः। तस्य समर्थनम् इदानीम् अग्रे करोति, दुष्करं किं महात्मनां। महान् जनाः भवन्ति चेत् तेषाम् ईदृश कष्टं दुष्करम् इति किमपि नास्ति। एतत् असाध्यम् इति वयं चिन्तयामः, तत् तेषां कृते साध्यं भवति इति समर्थनं करोति। दुष्करं, दुष्कार्यं, कष्टकार्यं, एतत् कार्यं यत् न साध्यम् इति महज्जनानां तत् न भवति एव इति एक जनरल स्टेट्मेंट। सामान्यवचनेन तस्य समर्थनं कृतमस्ति। पूर्ववाक्यं हनुमान् अब्धिम् अतरत्, एतत् सामान्यविषयः न। कति जनाः अथवा कः तरणं कर्तुं शक्नोति अथवा लङ्कनं कर्तुं शक्नोति, साध्यमेव नास्ति। किन्तु तस्य समर्थनं करोति, कथम् इति महात्मनाम् ईदृशकार्यं दुष्करं नास्ति इति। अस्तु, अन्य एकं पश्यामः। गुणवत् जनसंसर्गात् याति नीचोऽपि गौरवं पुष्पमालानुषङ्गेन सूत्रं शिरसि धार्यते। पुनः पठामि। गुणवत् जनसंसर्गात् याति नीचोऽपि गौरवं पुष्पमालानुषङ्गेन सूत्रं शिरसि धार्यते। इदानीं गुणवत्
जनसंसर्गात् गुणजनैः सह सम्पर्कः भवति चेत् याति नीचः अपि गौरवं, नीचः अत्यन्तं सामान्यः अल्पः, सः अपि गौरवं प्राप्नोति। तत् कारणं किम्? अत्र बुधजनैः सह तस्य सम्पर्कः अस्ति, उत्तम गुणयुक्तजनैः सह सम्पर्के अस्ति इति कारणात्, तैः सह सः व्यवहरति इति कारणात् नीचः अपि गौरवं प्राप्नोति। एतद् एकवाक्यम्। एतद् सामान्य वा अथवा विशेषः वा? एतद् सामान्यवाक्यम्। एतस्य समर्थनम् अग्रे करोति। कथं समर्थनं करोति इत्युक्ते पुष्पमालानुषङ्गेन, पुष्पमाला अस्ति, अत्र पुष्पमाला कथं भवति? पुष्पाणि सन्ति, अनन्तरम् एकं सूत्रं भवति, सूत्रे तस्य योजनं भवति, तेन कारणेन माला भवति। अतः एकं सूत्रम् अस्ति, अनन्तरं पुष्पाणि अपि भवन्ति। अतः पुष्पमालानुषङ्गेन सूत्रं सामान्य ट्वैन् सूत्रं शिरसि धार्यते। अत्र महिलानां शिरसि अथवा ईश्वरस्य शिरसि धार्यते। इदानीं सामान्यतया कोऽपि केवलम् एकं सूत्रम् अत्र उपरि शिरसि धार्यते वा? तद् न भवति, न धरति। किन्तु पुष्पाणि सन्ति, तैः सह सूत्रस्य सम्पर्कः जातः, युक्तः जातः इति कारणात् सामान्यसूत्रमपि शिरसि तस्य स्थानं मिलति इति। एतद् एक विशेष उक्तिः, स्पेसिफिक् इन्स्टेन्स्। अतः पूर्वं यत् उक्तं गुणवत्, अत्र सन्धिकारणात् इज् जातं, गुणवत् जनसंसर्गात् याति नीचोपि गौरवम्, एक स्टेट्मेंट उक्तिः, तद् सामान्य उक्तिः। तस्य समर्थनम् इदानीं कविः करोति। पुष्पमालानुषङ्गेन, यथा पुष्पाणां सङ्गमेन यदा सूत्रं शिरसि धार्यमानं भवति, शिरसि तस्य स्थानं मिलति, तादृशम् एतद् भवति। नीचः अपि तस्य गौरवं प्राप्नोति इति अत्र उक्तमस्ति। अन्य एकं पश्यामः। अगस्त्यः समुद्रम् अपिबत्, किम् असाध्यं महात्मनाम्? अत्र प्रथमम् एकः सूक्तिः अस्ति अथवा उक्तिः अस्ति, अगस्त्यः समुद्रम् अपिबत्। एतद् विशेष उक्तिः, स्पेसिफिक्। अगस्त्य विषये, अगस्त्य स्पेसिफिक् मुनिः। अगस्त्यः समुद्रम् अपिबत्, तस्य समर्थनं करोति। समुद्रपानं सामान्यविषयः वा? तद् सर्वे कर्तुं शक्नुवन्ति वा? न। अतः तस्य समर्थनम् आवश्यकम्। इदानीं समर्थनं करोति। कथं करोति इति, किम् असाध्यं महात्मनाम्? महात्मनाम् असाध्यम् इति किमपि नास्ति। ते यत् कर्तुम् इच्छन्ति ते कुर्वन्ति इति अत्र समर्थनं करोति। एतत् वाक्यं सामान्यवाक्यं, जनरल स्टेटमेंट। किम् असाध्यं महात्मनाम्, तद् समर्थनं करोति। पूर्ववाक्यं तद् स्पेसिफिक्, विशेषवाक्यं। तत्र अगस्त्य समुद्रम् अपिबत्। अस्तु, अग्रे अन्यम् एकं पश्यामः। भ्रष्टः सः आरक्षकैः गृहीतः, लवणं पीतवान् जलं पिबेत्येव। भ्रष्टः इत्युक्ते क्रूकेड्, ईदृशार्थे भ्रष्टः भवति। सः आरक्षकैः गृहीतः, आरक्षकः तं गृहीतवान्, कारणं विकेट् पर्सन्, क्रूकेट् पर्सन् इति अर्थे भवति भ्रष्टः। समाजे तस्य स्थानं नास्ति, अस्ति चेदपि दुराचारः कारणात् तस्य किमपि आदरः नास्ति, तादृशः भ्रष्टः। इदानीं तद् स्पेसिफिक्, विशेष एक उक्तिः। भ्रष्टः सः आरक्षैः गृहीतः, एषः जनरल स्टेटमेंट न, एक स्पेसिफिक इंस्टेंस। तस्य समर्थनं करोति। कथं करोति इति, लवणं पीतवान् जलं पिबेत्येव। यः लवणं खादति तस्य जलपानम् आवश्यकमेव भवति
इति समर्थनं करोति। अतः एकं दुष्कार्यं कृतवान्, अतः आरक्षकाः तं गृह्णन्ति इति अत्र समर्थनं कृतमस्ति। जनकः अष्टावक्रं सत्कृतवान्, महात्मानः खलु गुणग्राहिणः। अत्र जनकः अष्टावक्र एक पण्डितः। अष्टावक्रं तस्य शरीरे बहु कष्टं, वक्र शरीरं, अष्टवक्राणि सन्ति, पङ्कुः सर्वम् अस्ति, किन्तु महान् पण्डितः जनकः। जनकमहाराजा अष्टावक्रं सत्कृतवान्, तस्य पूर्ण आदरं दत्तवान्। सः पङ्गुः इति तस्य न निराकृतवान्। एतत् स्पेसिफिक् विशेष उक्तिः, तस्य समर्थं सामान्य उक्तिः। महात्मानः खलु गुणग्राहिणः, गुणयुक्तः जनकः महात्मा, अतः सः गुणसम्पन्नः। तेन कारणेन यत्र ज्ञानमस्ति तत्र आदरः ददाति इति अत्र समर्थनं करोति। बहूनाम् अपि असाराणां संहति कार्यसाधिका, तृणैः आरभ्यते रज्जुः, तया नागोपि बध्यते। अत्र एकः श्लोकः। बहूनाम् अपि असाराणां संहति, संहति इति संगतिः अथवा मेलनं, योजनं, तेन कारणेन एक अत्र किम् उक्तमस्ति, बहूनामपि सामान्यानां साधारणानाम्, अत्र तेषाम् एक बन्धनं, यूनियन्, संगतिः, संहतिः, कार्यसाधिका, कार्यसाधनाय भवति। एक जनरल स्टेटमेंट। बहूनामपि असाराणाम्, सार इत्युक्ते वयं वदामः सारवत् इति, सार किमपि अत्र वैशिष्ट्यम् अस्ति, सारः अस्ति। अत्र असाराणां सन्धिकारणात् ईदृशं भवति। बहूनामपि असाराणाम्, असाराणाम् इति अत्यन्तं सामान्य, किमपि अत्र सारः एव नास्ति। तेषां संगतिः अपि अत्र कार्याय भवति, कार्यसाधिका भवति इति प्रथम उक्तिः। तस्य समर्थनं करोति। कथं समर्थनं करोति? तृणैः आरभ्यते रज्जुः, रज्जुः रोप्, तत् कथं भवति इत्युक्ते तृणैः, नार् सामान्य तृणैः, तस्य एकैक तृणं स्वीकरोति, तस्य बलम् अस्ति वा? किमपि बलं नास्ति, किन्तु तथापि तृणैः एक रज्जुः निर्मिता भवति चेत्, रज्जुः किं करोति? नागोपि बध्यते। नाग इत्युक्ते गजः, गजस्य बन्धनं कर्तुम् अपि तस्य सामर्थ्यं भवति रज्जोः। किन्तु सा रज्जुः कथं सम्भवति इत्युक्ते अल्प तृणैः तद् निर्मितमस्ति, संगतिः, तृणानाम् एक संगतिः, तेन कारणेन रज्जुः। इदानीं तस्य रज्जोः शक्तिं पश्यामः चेत् असाध्यशक्तिं प्राप्ता रज्जुः, तेन तया रज्जुः तया गजस्य बन्धनमपि वयं कर्तुं शक्नुमः इति अत्र समर्थनं करोति। एतद् विशेषः। पूर्वं सामान्यः उक्तिः, तस्य समर्थनम् एक विशेष स्पेसिफिक् इन्स्टेन्स् उक्त्वा समर्थनं करोति। निधिप्राप्त्या निर्धनः धनिकः अभूत्। एक सामान्यः, धनं नास्ति, निर्धनिकः, सः एक लाटरी मध्ये धनं प्राप्तवान्, अतः इदानीं सः धनिकः जातः। एतद् स्पेसिफिक् विशेष उक्तिः।
तस्य समर्थनं करोति। कथं करोति? दैवम् अनुकूलं चेत् किं न साध्यते? दैवानुकूलः अस्ति चेत् सर्वं साध्यं भवति। तस्य उपरि देवस्य अनुग्रहः, तेन कारणेन एकः सामान्यः निर्धनः सः धनिकः जातः इति अत्र समर्थनम्। अस्तु, ईदृशम् अत्र अर्थान्तरन्यासे समर्थनं भवति, एक उक्तिः भवति, अनन्तरं तस्य समर्थनं भवति। समर्थनम् अन्य उक्तिद्वारा भवति। प्रथम उक्तिः सामान्यः भवति चेत् तस्य समर्थनं विशेष उक्तिद्वारा भवति। प्रथम उक्तिः विशेष भवति चेत् तस्य समर्थनं सामान्य उक्तिद्वारा भवति। अत्र एक उपमा उपमेय इति तादृश अत्र विषयः नास्ति। किमपि अत्र उपमानं नास्ति, किमपि उपमेयम् इति नास्ति। एक सूक्तिः तस्य समर्थनम् अन्य सूक्तिद्वारा भवति। तदेव अर्थान्तरन्यासः। अत्र किमपि सन्देहः अस्ति चेत् कृपया पृच्छतु। अस्तु, इतोपि PDF अपि पश्यामः। अत्र अभ्यासे किमपि अस्ति चेत् तदपि पश्यामः, अनन्तरं स्पष्टता भवति। एतत् बहुत्र एतस्य प्रयोगः अस्ति, अर्थान्तरन्यासः। अस्माकं एतद् स्वीकुर्मः चेत् सुभाषितानि, तत्र बहुत्र वयम् अर्थान्तरन्यासं द्रष्टुं शक्नुमः। अनन्तरं श्लेषः, श्लेषालङ्कारः। श्लेषः इत्युक्ते एक पदम् अस्ति, तस्य अर्थः केवलम् एक अर्थः इति न भवति, अनेकार्थाः भवन्ति पदम्। अतः अत्र श्लोके एकपदम् उक्तमस्ति, तद् एकरीत्या अर्थं बोधयति, पुनः तस्य एव अन्य पर्याय अर्थं स्वीकुर्मः चेत् तद् अन्यरीत्या अर्थं बोधयति। एतद् यमकम् अनन्तरं श्लेष मध्ये भेदः अस्ति। यमकमध्येपि भिन्नार्थे भवति, किन्तु यमकमध्ये द्विवारम् उच्चारणं भवति। एकवारं पदम् उच्चरितं भवति, तदनन्तरं पुनः तस्य उच्चारणं भवति। पूर्व उक्त पदस्य अर्थः, अनन्तरं परे तस्य पुनरावृत्तिः, तस्य अर्थः भिन्नः भवितव्यः, समानार्थे न भवति। समानार्थे भवति चेत् तत्र लाटानुप्रासः भवितुमर्हति, अन्य किमपि अनुप्रासः भवितुमर्हति। किन्तु अत्र भिन्नार्थे भवति चेत् द्विवारम् उक्तं भवति। एकवारम् उक्तं, तदनन्तरं तस्य एक अनुश्रुतिः, रेपटिशन् भिन्नार्थे भवति चेत् तत्र यमकं, तद् शब्दालङ्कारे वयं पठितवन्तः। इदानीम् अर्थालङ्कारे श्लेषः मध्ये पुनः भिन्नार्थे भवति, किन्तु भिन्नार्थ इत्युक्ते पुनः एक आवृत्तिः, अनन्तरं तत्र भिन्नार्थः इति न, एकवारमेव उच्चारणं भवति पदस्य, तस्य एव एकार्थं स्वीकुर्मः चेत् एकार्थं बोधयति, अन्य अर्थं पर्यार्थं स्वीकुर्मः चेत् अन्य विषयं बोधयति। तदेव पन् इति वदामः किल, तदेव श्लेषालङ्कारः। इदानीं पश्यामः चेत् सम्यक् अवगमनं भवति। ओके, उदाहरणमस्ति, कादम्बरी रसज्ञानाम् आहारोऽपि न रोचते। अत्र कादम्बरी एक काव्यं, बाणभट्टेन रचितं काव्यं, तद् गद्यकाव्यं। केवलं संस्कृते गद्यमपि काव्यम् इति अङ्गीकृतमस्ति। अन्यत्र सर्वासु भाषासु पद्यमेव काव्यम् इति स्वीकुर्वन्ति। अत्र संस्कृते गद्यमपि काव्यं भवति, किन्तु तदर्थम् अहं यत् लिखामि अथवा अन्य कोऽपि लिखति चेत् तद् गद्यं, तद् काव्यम् इति न भवति। तत् नियमाः सन्ति।
अतः एक उदाहरणं कादम्बरी बाणभट्टेन रचितं काव्यं तद् काव्यम् इति अङ्गीकृतं तद् पद्यरीत्या नास्ति गद्यरीत्या अस्ति अस्तु कादम्बरी तदेव कादम्बरी काव्यं रसज्ञानानाम् एतस्य रसं पिबन्ति अथवा आस्वादनं कुर्वन्ति कादम्बरीं पठित्वा तत्र विद्यमान रस आस्वादनं कुर्वन्ति नवरसाः भवन्ति किल तस्य आस्वादनं ये कुर्वन्ति तेषाम् आहारः अपि न रोचते भोजनम् इच्छन्ति सर्वदा पठन्तः भवन्ति कादम्बरी काव्यं पठन्तः भवन्ति तत्रैव तेषाम् इच्छा आसक्तिः भोजने नास्ति इति प्रथम एक अर्थबोधनं भवति इदानीं द्वितीय कादम्बरी तस्य एकः अन्य अर्थः अस्ति मधुपान कादम्बरी लिकर् कादम्बरी रसज्ञानां कादम्बरी रसम् अस्ति किल लिकर् ये तस्य पिबन्ति तेषामपि आहारः न रोचते आहारं नास्ति सर्वदा मधुपानं कुर्वन्ति इति द्वितीय अर्थे अन्य एक चमत्कार रीत्या अत्र अर्थबोधः भवति अस्तु अन्य एक पश्यामः मागे मेघे गतं वयः अत्र मागे इत्युक्ते माघमासे मेघे इत्युक्ते मेघे आकाशे मेघः अस्ति किल मेघे गतं वयः वयः इत्युक्ते एकः पक्षी पक्षी एव वयः पक्षी माघमासे मेघे एक पक्षी गतः सामान्य अर्थः अन्य एक अस्ति माघे महान् पण्डितः सः महाकाव्यं रचितवान् किल माघस्य शिशुपालवतम् अतः माघस्य काव्यपठने माघे अनन्तरं मेघे मेघदूतं कालिदासस्य काव्यम् अतः माघस्य काव्यपठने अथवा कालिदासस्य मेघदूत काव्यपठने गतं वयः वयः इत्युक्ते अत्र वयस् तमिळ्भाषायां वयस् आयुः गतः पश्यतु पूर्वं माघ तस्य अर्थद्वयम् अत्र माघमासः अनन्तरं माघ कविः तादृशम् अत्र अर्थकारणात् द्विविध पुनः अत्र मेघ अत्रापि पन् अस्ति केवलम् एकपदस्य एव अर्थद्वयम् इति नास्ति अन्य अर्थे इदानीं पश्यतु मेघ इत्युक्ते आकाशे विद्यमान मेघ क्लौड् अन्येक मेघ इत्युक्ते मेघसन्देशम् अथवा मेघदूतं कालिदासस्य काव्यम् अतः अत्र एकः क्लौड् अन्य एक काव्यम् अनन्तरम् अन्येक वयः तत्रापि पन् अस्ति वयः इत्युक्ते पक्षी वयः इत्युक्ते आयुः अतः एकैकस्य एकरीत्या एक अर्थबोधनं भवति अन्यरीत्या अन्य अर्थबोधनं भवति तदेव श्लेषालङ्कारः श्लेडै इति तमिळ्भाषायां वदामः अनन्तरम् अन्य एकः अस्ति सर्वदो माधवः रक्षतु सर्वदो माधवः रक्षतु माधवः विष्णुः सर्वदः सर्वं ददाति इति सर्वदः सर्वदः माधवः रक्षतु अस्मान् रक्षतु सामान्य एक अर्थः इदानीम् अत्र सर्वदा उमादवः इति अपि विभजनं कर्तुं शक्नुमः सन्धिकारणात् आ उ ओ भवति सर्वदा उमादवः इति लिखामः चेदपि तद् सर्वदो माधवः भवति सर्वदा माधवः तद् अपि सन्धिकारणात् ओकारः श्रूयते सर्वदो माधवः भवति इदानीं कथं वयं विभजनं कुर्मः सर्वदा माधवः
इति वयं विभजनं कुर्मः चेत् तत्र विष्णुपक्षे गच्छति। इदानीं सर्वदा उमादवः इति वयं विभजनं कुर्मः चेत् तत्र शिवं प्रति गच्छति। सर्वदा सर्वकालेषु पूर्वं सर्वदः इत्युक्ते सर्वं ददाति इति सर्वदः, तत्र भिन्नार्थे भवति सर्वदः। इदानीं सर्वदा सर्वदा इत्युक्ते सर्वकालेषु सर्वदा उमादवः, उमायाः दवः कः? शिवः। दवः इत्युक्ते पतिः, उमापतिः, उमायाः दवः शिवः रक्षतु। पूर्ववाक्यं पश्यामः चेत् विष्णुः रक्षतु, द्वितीयार्थे शिवः रक्षतु इति तदेव अत्र चमत्कारः, श्लेषः। अनन्तरं राजा मृदुलैः करैः जनानां हृदयं हरति। राजा मृदुलैः, मृदुल कठोर नास्ति, सॉफ्ट, करैः टैक्स। राजा मृदुलैः करैः जनानां हृदयं हरति। लो टैक्स करोति चेत् जनाः इच्छन्ति एव। तेन कारणेन आयाकर भवन् इति, इन्कम् टैक्स् भवनं तस्य नाम आयाकर भवन् इति वदति। करग इत्युक्ते टैक्स्। अस्तु, करग इत्युक्ते बहु अर्थः भवति। एक अर्थः करग टैक्स्। अन्य राजा, राजा इत्युक्ते अत्र चन्द्रः। राजा मृदुलैः करैः, मृदुलकरैः अत्र रेस्, मृदुलैः करैः जनानां हृदयं हरति। इन्दुः अथवा चन्द्रः तस्य मृदुल किरणैः जनानां हृदयं हरति। अत्र यदा राजा तस्य अर्थद्वयम्, एकः राजा इत्युक्ते महाराजः राजा, अन्य एकः राजा इत्युक्ते चन्द्रः। चन्द्रः इति करोति चेत् पुनः राजा इत्युक्ते मृदुलकरैः, अत्र टैक्स् भवति। चन्द्रः तत्र टैक्स् भवति वा? चन्द्रः टैक्स् न भवति। तत्र पुनः करैः, तत्र पुनः एक पन् अस्ति, अन्य अर्थे स्वीकरणम्। अत्र किरणैः इति अर्थे करः इति। मनुष्यः भवति, करः इत्युक्ते हस्तः इति अर्थे भवति। अतः एतत् भिन्न भिन्न रीत्या कारणम् एकपदस्य एक अर्थः इति नास्ति, एकपदस्य बहु अर्थाः भवन्ति इति कारणात् किम् अर्थं वयं स्वीकृत्य अत्र बोधयामः, तात्पर्यं वदामः इति अत्र श्लेषः, अत्र श्लेषालङ्कारः, अत्र चमत्कारः अस्ति एव। अनन्तरं नीलकण्ठो विराजते, नीलकण्ठः विराजते, सन्धिकरणं नीलकण्ठो, नीलकण्ठः, नीलकण्ठः कः? नीलकण्ठः शिवः। हलाल विषं अत्र कण्ठे अस्ति इति कारणात् तद् नील दर्शनं भवति, दृश्यते, तस्य कण्ठः नीलवर्णेन दृश्यते, अतः सः नीलकण्ठः। नीलकण्ठः विराजते, शिवः विराजते, परमेश्वरः विराजते। अन्यत् नीलकण्ठः इत्युक्ते मयूरः, मयूरस्य कण्ठः अपि नीलः भवति इति कारणात् नीलकण्ठः इत्युक्ते मयूरः, मयूरः विराजते। एकपक्षे परमेश्वरः विराजते, अन्यपक्षे एक मयूरः, मयूरः विराजते। अतः अत्र एक पन् अस्ति, क्लेशः अस्ति। अनन्तरं वृद्धिं को वा न वाञ्छति, वृद्धिं को वा न वाञ्छति। वृद्धि इत्युक्ते ग्रोत्, वृद्धिः, वृद्धिः को वा न वाञ्छति इत्युक्ते कः न इच्छति, सर्वे इच्छन्ति एव। अतः वृद्धिः, धनवृद्धिः भवतु, अन्य कुटुम्बे वृद्धिः भवतु, सर्वत्र धान्यवृद्धिः भवतु, वृद्धिः सर्वे इच्छन्ति एव। अनन्तरम् अन्यः वृद्धिं को वा न वाञ्छति। वृद्धिः इत्युक्ते अत्र इण्ट्रेस्ट्। यदा वित्तकोशे वयं धनं स्थापयामः चेत् तत्र किं मिलति, एक इण्ट्रेस्ट् मिलति किल। इण्ट्रेस्ट् को वा न वाञ्छति, न इच्छति, सर्वे इच्छन्ति किल। इतोपि 9% वा 10% भवतु, 10% वा 11%, 11% भवतु इति इच्छा भवति किल। अतः वृद्धिः अर्थद्वयम्, अत्र
श्लेषः वृद्धिः इत्युक्ते वर्धनम् इति अर्थे वृद्धिः इत्युक्ते अत्र इण्ट्रेस्ट् इति अर्थे अतः अत्र पन् अस्ति अत्र श्लेषः अस्ति माधवं सेवते लोकः माधवं सेवते लोकः माधवः विष्णुः माधवं सेवते लोकः प्रथमपक्षे एकः अर्थः भवति अनन्तरं माधव इत्युक्ते वसन्त ऋतुः सर्वे वसन्त ऋतुम् इच्छन्ति किल अतः माधवं वसन्त ऋतुं सेवते लोकः अस्तु इदानीं किमपि अत्र सन्देहः अस्ति वा सन्देहः अस्ति चेत् पृच्छतु सामान्यतया अत्र श्लेषः अनन्तरं यमकं यमकं मध्येपि भिन्नार्थे भवति श्लेषः मध्येपि भिन्नार्थे भवति यमकमध्ये भिन्नार्थः भवति किन्तु द्विवारम् उच्चारणं भवति पदस्य द्विवार उच्चारणं भवति पूर्वम् एक अर्थे भवति परपदं समानपदं समान उच्चारणं पुनःश्रुतिः एव तस्य भिन्नार्थे अर्थबोधनं भवति तद् यमकम् अत्र शेषमध्ये द्विवारम् उच्चारणं न भवति पुनःश्रुतिः न भवति एकवारमेव तस्य उच्चारणं भवति किन्तु तस्य तद् केवलम् एकपदम् इति न एकपदं भवतु पदद्वयं भवतु पदत्रयं भवतु एकैकपदस्य एकार्थं स्वीकृत्य एक अर्थबोधनं भवति तात्पर्यं भवति अनन्तरं तस्यैव पर्याय अर्थं स्वीकृत्य एक अन्य तात्पर्यबोधनं भवति तदेव चमत्कारः तत्र एतत् सर्वं वयं दृष्टवन्तः इदानीम् अभ्यासं कुर्मः अत्र तृतीयः यथा सूचनं कुरुत सुजनो न याति विकृतिं परहितनिरतो विनाशकालेऽपि चेदेपि चन्दनतरुः सुरभयति मुखं कुटारस्य एक श्लोकः अस्ति सुजनो न याति विकृतिं परहितनिरतो विनाशकाले अपि परहितनिरतः सर्वदा अन्येषां हितं कर्तुम् इच्छन्तः जनाः सुजनाः सज्जनाः न याति विकृतिं तेषां स्वभावतः सुजनः कः सुजनः परहितनिरतः सर्वदा अन्येषां हितं कर्तुं यः सिद्धः अस्ति तादृशसज्जनः विनाशकाले अपि तस्य कष्टकाले अपि विकृतिं न याति तस्य स्वस्वभावं न त्यजति विकृति अन्य रीत्या तस्य अपोसिट् तद् सः न करोति इति अत्र प्रथमवाक्ये अस्ति अनन्तरम् एतदेव एक उक्तिः एतत् सामान्य उक्तिः सज्जनः सर्वदा तस्य सज्जनतां रक्षति हितकार्यं रक्षति कष्टकाले अपि विनाशकाले अपि तस्य यत् स्वभावकार्यं हितकार्यम् अन्येषां हितकार्यं न त्यजति विपरीतकार्यम् अन्यायं न करोति इति पूर्व पङ्क्तिमध्ये एक उक्तिः अस्ति तद् सामान्य उक्तिः तस्य समर्थनम् इदानीं करोति कथं समर्थनं करोति चेदेपि चन्दनतरुः सुरभयति मुखं कुटारस्य इदानीम् एकः वृक्षः अस्ति चन्दनवृक्षः अस्ति तस्य एकः कुटारेण तस्य कर्तनं करोति तस्य कर्तनं नष्टं भवति इदानीं तथापि चन्दनतरुः तस्य स्वभावः किं चन्दनसुगन्धं ददाति तस्य कर्तनं करोति कुटारः तस्य मुखे अपि तद् सुगन्धं यच्छति इति अत्र द्वितीयपङ्क्तिमध्ये उक्तमस्ति अतः एतद् विशेषः एक चन्दनतरुः विशेषः अतः पूर्वं यत् उक्तं तद् सामान्यः तस्य समर्थनं कथं करोति इत्युक्ते एक चन्दनतरु तस्य उदाहरणं दत्वा समर्थनं करोति उक्तिद्वारा समर्थनं करोति विशेष उक्तिद्वारा समर्थनं करोति अस्तु अत्र सामान्यः कः कपि वदति वा
सुजनः सुजनः सुजनो सुजनो न याति पूर्णतया वक्तव्यं सुजनः न याति विकृतिं सुजनो न याति अस्तु सन्धिकारणात् सुजनो भवति सुजनः न याति अन्वयं कुर्मः चेत् सुजनः न याति विकृतिं परहितनिरतः तद् सामान्यः अनन्तरं विशेषः कः छेदे अपि चन्दनतरुः छेदेऽपि चन्दनतरुः सुरभयति मुखं कुटारस्य तद् विशेष उक्तिः विशेषः कः केन कस्य समर्थनं कृतम् कोऽपि वदति वा सामान्यस्य समर्थनं कृतं समर्थनं केन कृतं विशेषेण विशेषेण सामान्यर्थं सामान्यस्य समर्थनं कृतम् इदानीं स्पष्टं स्थापयतु मनसि पूर्वं यत् उक्तम् अस्ति तस्य समर्थनं परे भवति इदानीम् अत्र पूर्वं किम् अस्ति सामान्यम् इति वयं सर्वे उक्तवन्तः अतः सामान्यस्य समर्थनं भवति कस्य समर्थनं भवति सामान्यस्य समर्थनं भवति तद् केन भवति एक विशेषण तद् सर्वदा सामान्यस्य समर्थनम् इत्युक्ते तस्य समर्थनं विशेषेण भवति अथवा पूर्वं विशेषः भवति विशेषस्य समर्थनं सामान्येन भवति तद् विपरीतं भवितव्यमेव तद् नियमः तान्तरन्यास अलङ्कारस्य लक्षणं सामान्यस्य समर्थनं विशेषेण भवति विशेषस्य समर्थनं सामान्येन भवति जनरल स्टेटमेंट to be justified by a specific statement to be justified by a general statement अस्तु पादकमलम् इत्यत्र उपमानं किम् उपमेयं किं कयोः अभेदः अत्र वर्णितः पादकमलं कोऽपि वदति वा उपमानं कमलम् उपमेयं पादः उपमानयोः अभेदः वर्णितः कयोः अभेदः वर्णितः उपमान उपमेयोः उपमान उपमेययोः अभेदः अत्र वर्णितः कारणं पादमेव कमलम् इति अस्ति अनन्तरं पादः एव कमलं पादकमलम् अत्र पादः अनन्तरं कमलं द्वयोः मध्ये भेदः नास्ति अतः एतस्य अलङ्कारस्य नाम किम् रूपकम् अत्र न पृष्टः तथापि अस्माभिः वक्तव्यम् एतत् रूपक अलङ्कारस्य एक उदाहरणम् अलङ्कारः कः इति पृच्छति चेत् रूपकम् इति वक्तव्यम् अस्तु माधवं सेवते लोकः अत्र कस्मिन् अंशे श्लेषः अस्ति माधवे श्लेषः तदेव अर्थद्वयं बोधयति इति कारणात् अत्र एक पन् भवति श्लेषः भवति अनन्तरं श्लेषविशिष्टस्य पदस्य अर्थद्वयं किम् माधवः इत्युक्ते कृष्णः अनन्तरम् अन्य माधवः इत्युक्ते वसन्त ऋतु उमापतिशिवः उमापतिशिवः न न न न अत्र कुत्र अस्ति माधव इत्युक्ते माधवः इत्युक्ते अत्र विष्णुः एव किल विष्णुः वसन्त ऋतु अनन्तरं वसन्त ऋतुः माधवः इत्युक्ते मा लक्ष्मी लक्ष्म्याः दवः पुनः विष्णुः एव अत्र उमा इति पदम् आगच्छति चेत् एव अत्र उमाधवः अत्र शिवः इति वक्तुं शक्नोति माधवः इत्युक्ते कथम् अत्र शिवः भवति न भवति माधवः मा इत्युक्ते लक्ष्मी एव माधवः इत्युक्ते लक्ष्म्याः दवः विष्णुः
अतः विष्णुः इति वदतु अथवा कृष्णः इति वदतु माधवः। अन्य अर्थः कः अर्थः? अन्य अर्थः वसन्त ऋतुः। वसन्त ऋतुः उत्तमं। माधवः इत्युक्ते विष्णुः अथवा कृष्णः। इदानीं वयं PDF पठामः। रूपकविषये वयं पुस्तके दत्तमस्ति, तद् वयं पठितवन्तः। इदानीं किञ्चित् अत्र काव्ये रूपकस्य उदाहरणानि वयं पश्यामः। लक्षणं तद् रूपकम् अभेदो यः उपमान उपमेययोः काव्यप्रकाशे मम्मटः लिखितवान् अस्ति। तद् रूपकम्। अत्र अभेदः, रूपकम् अभेदः। कुत्र अभेदः? अत्र उपमान उपमेययोः, तदपि अत्र लिखितमस्ति। उपमान उपमेययोः मध्ये यत्र अभेदः अस्ति तत्र रूपकालङ्कारः। अभेदो भासते यस्मिन् उपमान उपमेययोः। अन्य येन कदापि लिखितमस्ति। अभेदः भासते, अभेदः भासते इति अभेदः अस्ति यस्मिन् उपमान उपमेययोः अभेदः अस्ति चेत् तद् रूपकम्। यत्र उपमान उपमेययोः मध्ये अभेदः वर्ण्यते तत् रूपकम्। रूपकं रूपिता आरोपात् विषये निरपहन्नवे निरपह्नवे। तद् साहित्यदर्पणे विश्वनाथः लिखितवान् अस्ति। अत्र कः उक्तवान् अस्ति? रूपकं रूपिता आरोप विषये। अत्र उपमानम् उपमेयम्, उपमेयस्य उपरि उपमानम् आरोपितम् अस्ति। अनन्तरं सः वदति निर् अपह्नवे। अपन्नवे इत्युक्ते अत्र निराकृतः न भवति, अपन्मुतिः न भवति। एकः अपन्मुतिः अलङ्कारः अपि अस्ति। तद् अस्माकं कोविदस्तरे नास्ति। अपन्मुति अलङ्कारः न भवतु इति अत्र वदति सः। अपन्मुति मध्ये किं भवति इत्युक्ते एतद् निराकारं कुर्वन्ति। उदाहरणार्थं कामिनी अस्ति अथवा नायिका अस्ति। नायिका वदति एतत् मुखं नास्ति चन्द्रः इति वदति। नायिकायाः मुखं चन्द्रः इव इति वदति चेत् तत्र किमस्ति? कोऽपि वदति वा? नायिकायाः मुखं चन्द्रः इव अस्ति। उपमालङ्कारः। उपमालङ्कारः। उत्तमं। नायिकायाः मुखचन्द्रं मया रोचते इति वदति चेत् रूपकम्। अत्र रूपकं रूपकम् एव चन्द्र किं न तद् रूपकम् उत्तममेव। अनन्तरम् इदानीं सः वदति मम नायिकायाः मुखं न चन्द्रः इति वदति। मुखम् एतत् मुखं न चन्द्रः इति वदति। तत्र अपन्हुति। यत् उपमेयम् अस्ति तद् निराकरोति। तद् निराकृत्य उपमानं तत्र आनयति। मुखं चन्द्रः एव एकः भिन्नविषयः, मुखमेव चन्द्रः एकः अन्यविषयः। एतद् मुखं नास्ति चन्द्रः, एतद् मुखं नास्ति कमलम् इति वदति चेत् तत्र यत् सत्यम् अस्ति तस्य निषेधं करोति, यत् असत्यम् अस्ति उपमानं तस्य पूर्णतया अत्र आनयति। तत्र अपन्मुति अलङ्कारः भवति। एतत् सर्वम् अत्र नास्ति इति वदति। शान्तिमन्त्रं वदति वा? समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामय, सर्वे भद्राणि पश्यन्तु, मा कच्चित् दुःखभाग् भवेत्।
ॐ शान्ति शान्ति शान्तिः।